ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अष्टादशोऽध्यायः। अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। मोक्षसंन्यासयोगः। श्रीभगवानुवाच श्रीभगवानुवाच ययातो धर्मकामार्थान् ययातु धर्मकामार्थान् धृत्या धारयतेऽर्जुन धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी। धृतिः सा पार्थराजसी। ययातो धर्मकामार्थान् धृत्या धारयतेऽर्जुन ययातु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी। प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी। ययातो धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी। ययातु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी। यया स्वप्नं भयं शोकं यया स्वप्नं भयं शोकं विषादं मदमेव च विषादं मदमेव च न विमुञ्चति दुर्मेधा न विमुञ्चति दुर्मेधा धृतिः सा पार्थतामसी। धृतिः सा पार्थतामसी। यया स्वप्नं भयं शोकं विषादं मदमेव च यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थतामसी। न विमुञ्चति दुर्मेधा धृतिः सा पार्थतामसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थतामसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थतामसी। सुखं त्विदानीं त्रिविधम् सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति दुःखान्तं च निगच्छति। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। यत्तदग्रे विषमिव यत्तदग्रे विषमिव परिणामे मृतोपमम् परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम्
तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् आत्मबुद्धिप्रसादजम् यत्तदग्रे विषमिव परिणामे मृतोपमम् यत्तदग्रे विषमिव परिणामे मृतोपमम् सत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसाद्यजम् तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम् यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम् यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् यत्तदग्रे मृतोपमम् परिणामे विषमिव परिणामे विषमिव तत्सुखं राजसंस्मृतम् तत्सुखं राजसंस्मृतम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् हरिः ॐ तत्सत् हरिः ॐ तत्सत्